समारोप कार्यक्रमोऽयं वेदघोषपुरस्सरम् आरभ्यते। वेदघोषं करोति गुरुकुलीयच्छात्रः समीरचरणः। ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम शन्नो मित्रश्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् वक्तारम्। ओम शांति शांति शांतिः। वेदविज्ञान गुरुकुलपक्षतः वेदविज्ञान शोधसंस्थानपक्षतश्च वर्षत्रयात् प्राक् सारस्वत ग्रंथाध्ययनमाला इति कार्यक्रमोऽयम् आरब्धः वर्तते। तत्र एतावता भामती लघुवासुदेवमननं मानमेयोदयः ज्योतिर्विज्ञानं सिद्धान्तकौमुदी इत्येते कार्यक्रमाः सञ्चालिताः वर्तन्ते। अस्मिन् सत्रे सिद्धान्तबिन्दुः इति शार्ट् टर्म् सर्टिफिकेट् कोर्स् आरब्धम्। तत्र उद्घाटनसत्रञ्च जान्वरी मासस्य 20तमे दिनाङ्के आसीत्। तत्र राष्ट्रीयसंस्कृतविश्वविद्यालयस्य वेदान्तविभागाध्यक्षाः आचार्याः के गणपतिभट्टाः सारस्वत अतिथिरूपेण समायाताः। तत्र तैः सिद्धान्तबिन्दोः विषयवैशिष्ट्यं गाम्भीर्यञ्च सुनिपुणं प्रतिपादितं। ततः मासद्वयं यावत् प्रतिसप्ताहम् अस्य पंक्तिशः अध्ययनं संवृत्तं। तत्र वेदविज्ञान गुरुकुलस्य छात्रचराः व्याख्यातृत्वेन समाहूताः आसन्। तत्र सहायकाचार्याः डॉक्टर पुष्करदेव पूजारी वर्याः, सहायकाचार्याः डॉक्टर रघुवर्याः, सहायकाचार्यावर्याः, सहायकाचार्याः नचिकेतसः, भोजराजाचार्याश्च एते व्याख्यातृरूपेण समागत्य अत्यन्तं सरलतया सरसतया च निरूपितवन्तः। मध्ये प्रथम श्लोकार्थ विमर्श विषये विशेषोपन्यासं कर्तुं सहाचार्याः नागराजभट्टाः तिरुपतिस्थाः समायाताः आसन्। अधुना अस्य कार्यक्रमस्य अन्तिमे सोपाने समारोह सत्रे वयं स्मः। अत्र सारस्वत अतिथिरूपेण समायाताः सन्ति आचार्याः गणेश ईश्वर भट्टाः, केन्द्रीय संस्कृत विद्यालये शृंगेरी परिसरे अद्वैत वेदांत विद्याशाखायां गंगाधरेन्द्र सरस्वती स्वामिनाम् अन्तिके कृत वेदांताध्ययनाः एते वर्तन्ते। किंच शृंगेरीस्थ वाक्यार्थ सभासु प्रतिभागिनः सुवर्णांगुलीयकेन भूषिताः आशुकवयः अनेकेषां पुस्तकानां लेखकाः युवविद्वत्सु अग्रगण्याः वर्तन्ते। एतेभ्यः आचार्येभ्यः वेदविज्ञान गुरुकुलपक्षतः वेदविज्ञान शोधसंस्थानपक्षतः च स्वागतं व्याहरामि। एवं आचार्याः रामचन्द्रभट्टाः अपि अस्यां सभायाम् आध्यक्षं वहन्ति। यस्यास योगविश्वविद्यालयस्य विश्रान्तकुलपतयः वराहमिहिर अड्वान्स्ड सेंटर मध्ये निदेशकाः गुरुकुलानां मार्गदर्शकाः वेद वर्तन्ते। एतेभ्यः आचार्येभ्यः वेदविज्ञान गुरुकुलपक्षतः वेदविज्ञान शोधसंस्थानपक्षतः च हार्दं स्वागतं व्याहरामि। सम्प्रति
आचार्याः गणेश ईश्वरभट्टाः सम्प्रार्थ्यन्ते यत् स्ववचोभिः अस्मभ्यं मार्गं निर्दिशन्तु इति। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। वेदान्तार्थतदाभास क्षीरनीरविवेकिनं नमामि भगवत्पादं परहंसधुरन्धरम्। उभयेषां शृङ्गेरिजगद्गुरूणां चरणकमलयोः साष्टाङ्गप्रणामान् आदौ समर्पयामि। ततः वेदविज्ञानगुरुकुलं वेदविज्ञानशोधसंस्था इत्यनयोः संस्थयोः सहभागित्वे सारस्वत अध्ययन ग्रन्थमालायां सिद्धान्तबिन्दुः इति अनेकेभ्यः दिवसेभ्यः पाठ्यक्रमप्रमाणपत्रम् इति नाम्ना एकः विशिष्टः आचार्यः किञ्चित् ध्वनिः न श्रूयमाणः नास्ति। लाभं प्राप्नुवन्तः सन्ति। श्रीमताम् आचार्याणां रामचन्द्रभट्ट कोटेमनिवर्याणां मार्गदर्शनमेव सर्वस्यापि निदानम् इति वयं जानीमः। तेभ्यः अपि प्रणामान् अहं समर्प्य एवम् अत्र समवेतेभ्यः गुरुकुलस्य प्राचार्येभ्यः महाबलेश्वरभट्टवर्येभ्यः एवं तत्रत्येभ्यः सर्वेभ्यः आयोजकेभ्यः एवं अध्यापकेभ्यश्च सन्तु मदीयाः प्रणामाः। विषयं समारभे जानन्ति भवन्तः अयं सिद्धान्तबिन्दुग्रन्थः विश्रुतः वर्तते। मधुसूदन सरस्वती श्रीचरणाः तादृशाः विद्वांसः ये वेदान्तविद्यावैभव विभूषिताः तार्किकशिरोमणयः एवं भक्ताग्रेसराः परमहंसपरिव्राजकाः एवं गुणविशेषणविशिष्टाः ते वेदान्तार्थम् अनायासेन ज्ञातुम् इमं सिद्धान्तबिन्दुग्रन्थं रचयामासुः। अत्यन्तं संक्षेपेण सारल्येन वेदान्तार्थाः अत्र निरूपिताः। वस्तुतः अत्र बिन्दुरूपेण कश्चन विषयः उपस्थापितः इति नास्ति। अयन्तु सिद्धान्तबिन्दुः न सिद्धान्तसिन्धुः इति अहं चिन्तयामि। यतः तथा शास्त्रीयरीत्या अत्र सिद्धान्ताः संक्षेपेण सर्वेपि प्रतिपादिताः सन्ति। मया कश्चन विषयः अस्मिन् अवसरे वक्तव्यः इति चिन्तितम्। सिद्धान्तबिन्दुग्रन्थे 8म श्लोकस्य व्याख्यानावसरे जगत्सृष्टिः निरूपिता। तत्प्रसङ्गात् तत्रैव पञ्चीकरणमपि निरूपितम्। इमं विषयम् आदाय कश्चन विचारः प्रस्तूयते। एवं शीर्षकम् अस्य भवतु त्रिवृत्करणम् उत पञ्चीकरणम् इति। किमर्थम् एवं शीर्षकम्? शास्त्रे पञ्चीकरणं प्रसिद्धमस्ति। परमेश्वरः पञ्चभूतानि ससर्ज। आदौ यानि सृष्टानि भूतानि तानि अपञ्चीकृतानि भवन्ति। अनन्तरं सूक्ष्मभूतेभ्यः सूक्ष्मशरीरमपि उत्पाद्य स एव परमेश्वरः तद्भोगाय अर्थात् जीवस्य
भोगसम्पादनम् अत्र भवेत्। भोक्ता हि जीवः, तस्य भोगार्थमेव इयं सृष्टिः। अतः तद्भोगाय पुनर्भोग्य भोगायतन जन्मने पंचीकरोति भगवान् प्रत्येकं वियदादिकम् इति विद्यारण्यमुनीनां वचनमस्ति। जीवस्य भोग्यवस्तूनां सर्जनाय पंचीकरणं करोति, स एव परमेश्वरः स्रष्टा। तत्र पंचीकरण प्रक्रिया प्रसिद्धा वर्तते। संक्षेपेण तस्य स्वरूपम् अन्वदामि। पंचभूतानि सृष्टानि। तत्र आकाशः इत्युक्तौ केवलम् आकाशः, एवं केवलं वायुः, तथैव केवलम् आपः, तेजः, आपः, पृथ्वी। पंचीकरण प्रक्रियायां प्रसिद्धः श्लोकः यथा वर्तते, द्विधा विधाय चैकैकं चतुर्धा प्रथमं पुनः स्वस्वेतरद्वितीयांशैः योजनात् पंच पंचते। अस्य श्लोकस्य अर्थः स्फुटः अस्ति। आकाशादीनां भूतानां मध्ये प्रत्येकमपि भूतम् आदौ द्वेधा विभज्यते। अनन्तरं तत्र प्रथमार्धस्य पुनः चतुर्धा विभागः क्रियते। ते च चत्वारः भागाः अन्येषु भूतेषु गच्छन्ति। तेभ्यश्च चतुर्भ्यः भूतेभ्यः चत्वारः अंशाः अत्र समायान्ति। एवम् अर्धांशेन तत्तद्भूतम् इतरार्धभागे इतरभूतानाम् अंशाः मिलित्वा पञ्चापि भूतानि पञ्चात्मकानि भवन्ति। पंचीकरणे सति स्थूलत्वम् आपद्यते, येन जीवः तत्तत् विषयेभ्यः तत्तद् भोगम् अनुभवति। अस्य पंचीकरणस्य मूलं किम्? पंचीकरणे किं प्रमाणम् इत्युक्तौ ग्रन्थेषु त्रिवृत्करणश्रुतिः प्रदर्श्यते। छान्दोग्योपनिषदि एवमस्ति, तासां त्रिवृतम् एकैकां करवाणि इति परा देवता तेजोबन्नानि अर्थात् तेजः, आपः, पृथिवी इत्येतानि त्रीणि भूतानि सृष्ट्वा ततः त्रिवृत्करणम् अकरोत्। त्रिवृत् इति शब्दः अनेकेषु अर्थेषु प्रयुज्यते। आयुर्वेदे कश्चन औषधविशेषे एवं कर्मकाण्डेपि यज्ञः इत्यस्मिन् अर्थे त्रिवृत् इति शब्दः प्रयुज्यते। यतः त्रिभिः ऋग्यजुस्सामवेदैः यज्ञः निर्वर्त्यते। एवं त्रिवृदग्निष्टोमः, त्रिवृद्धियज्ञः इत्यादि वचनानि। विशिष्य स्तोत्रीयसंज्ञकाः काश्चन ऋचः भवन्ति। तासां ऋचां नवानां ऋचां नवकं त्रिवृत् इति शब्देन उच्यते। तत्र त्रिवृत् इति शब्द एव त्रिः इति आवृत्तिः कर्तव्या। त्रेधा त्रिगुणान्विते अर्थात् मिलित्वा वदामश्चेत् नव सम्पद्यन्ते। नवानां ऋचाम् अयं समुदायः त्रिवृत् इति। वेदान्ते त्रिवृत् इति शब्दं यदा विचारयामः तत्र त्रिधा वृता अथवा त्रिभिः अवयवैः वृता तद् त्रिवृत् इत्युच्यते। एवं तस्य शब्दस्य व्युत्पत्तिः उच्यते, त्रीन् अवयवान् वृणोति अथवा त्रिभिः अवयवैः वृता। अर्थः समानः। त्रिवृत् इत्युक्तौ त्रिभागं, त्र्यंशम् अथवा त्र्यात्मकम् इति अर्थः आयाति। तर्हि परमेश्वरः यदा त्रिवृत्करणं करोति, पंचीकरणापेक्षया कश्चन तत्र क्रमः अन्यथा भवति। प्रथमं भूतेषु द्वेधा विभागः, अनन्तरं प्रथमार्धे पुनः द्वेधा विभागः, तच्च भागद्वयम् इतरेषु भूतेषु गच्छति। इतर तत्र भूतद्वयमेव अस्ति। अतः ध्वनिः न श्रूयते। इदानीं श्रूयते वा?
आम सर्वत्र श्रूयते, अत्र तु श्रूयते सम्यक्। अनुवर्तयामि। सರಿ। तत्र त्रिवृत्करणे प्रथमार्धे यद्भागद्वयं कृतं तद्भागद्वयम् अन्यत्र गच्छति, अनन्तरं ततः भूतद्वयात् अंशद्वयम् अत्र आयाति इति एकैकमपि भूतं त्र्यंशं भवति, त्रिभागं भवति। अयमर्थः साक्षात् छान्दोग्य उपनिषदि षष्ठाध्याये उक्तः तासां त्रिवृतम् एकैकां करवाणि इति। इयं त्रिवृत्करणश्रुतिरेव पञ्चीकरणप्रक्रियायाः मूलम् इति वयम् अनेकेषु ग्रन्थेषु पठामः। किन्तु अत्र ग्रन्थे यदा सिद्धान्तबिन्दुग्रन्थे पञ्चीकरणस्य निरूपणम् आरब्धं तत्र केषाञ्चन विमितिरस्ति इति प्रारब्धमस्ति। केषाञ्चन पञ्चीकरणविषये विवदन्ते इति अष्टमश्लोकस्य व्याख्यानावसरे एवं तत्र ग्रन्थे पङ्क्तयः सन्ति। अत्र च त्रिवृतम् एकैकां करवाणि इति श्रुतेः त्रिवृत्कुर्वत उपदेशात् इति सूत्राच्च त्रयाणामेव मेलनप्रतीतेश्च त्रिवृत्करणमेव केचिन् मन्यन्ते। अग्रेपि ते वियदधिकरणन्यायेनैव निराकृताः इत्यारब्धम्। तर्हि पञ्चीकरणं न सम्भवति, पञ्चीकरणे प्रमाणं नास्ति, पञ्चीकरणापेक्षया श्रुतत्वात् त्रिवृत्करणमेव युक्तम् इति कथम् अयं विषयः समागतः इति चिन्त्यमाने भामती प्रस्थाने त्रिवृत्करणम् आदृतम्। सर्वादौ अस्य मूलम् ईक्षत्यधिकरणभाष्ये भाष्यकारेरुक्तम् एवमस्ति। भाष्यं तस्यैव प्रकृतस्य सच्छब्दवाच्यस्य ईक्षणपूर्वकं तेजः प्रभृतेः स्रष्टृत्वं दर्शयति इत्यस्ति भाष्यम्। अत्र तेजः प्रभृतेः इति कथनेन तेजसः प्रथमं सृष्टिः इति प्रतीयते। किन्तु कथं भाष्यकारेरेवम् उक्तं यस्मात् पञ्चापि भूतानि सृज्यन्ते, तर्हि प्रथमं किं सृज्यते? आकाशं सृज्यते। भाष्यकारैः तर्हि तेजः प्रभृति इति कुतः उक्तम् इति कश्चन प्रश्नः। तत्र इदं समाधानं पञ्चापि भूतानि सृज्यन्ते, तथापि भाष्यकारैः कुतः एवम् उक्तम्? अत्र छान्दोग्यश्रुतेः व्याख्यानं भवति। वस्तुगत्या वियदधिकरणे न वियदश्रुतेः इत्यारभ्य वियत् आकाशः उत्पद्यते न वा इति विचार्य आकाशस्य उत्पत्तिः नास्ति इत्युक्त्वा अनन्तरं सिद्धान्तः कृतः आकाशः अपि उत्पद्यते। कुतः? प्रतिज्ञासिद्धेः। तत्र छान्दोग्य उपनिषदि येनाश्रुतं श्रुतं भवति इत्यादिना एकविज्ञानेन सर्वविज्ञानं प्रतिज्ञातं। तर्हि सर्वमपि जगत् यदि ब्रह्मणः उत्पद्यते तदानीम् उत्पन्नस्य जगतः ब्रह्म अव्यतिरेकात् ब्रह्मज्ञाने उपादानकारणीभूते ब्रह्मणि ज्ञाते सति तद्विकारः सर्वोपि ज्ञायते। अतः इयं प्रतिज्ञा कदा उपपद्यते? सर्वोपि प्रपञ्चः ब्रह्मणः उत्पद्यते इति स्वीकारः। यदि आकाशः नोत्पद्येत तर्हि इयं प्रतिज्ञा विरुध्येत। तस्मात् तस्मिन् अधिकरणे वियतः आकाशस्य सृष्टिः साधिता एवं वायोरपि सृष्टिः वर्तते इति अग्रे तत्रैव उक्तम्। एवं सति भाष्यकारैः कथं तेजः प्रभृतेः इत्युक्तम् इत्युक्तौ इति इदम् अधिकरणं नास्ति इति कृत्वा उक्तम्। अर्थात् भाष्यकाराः छान्दोग्यश्रुतेः व्याख्यानं कुर्वन्तः सन्ति। छान्दोग्यश्रुतिः
भूतानां सृष्टिं श्रावयति त्रिवृत्करणनिरूपणार्थम्। त्रिवृत्करणं तत्र प्रतिपादनीयमस्ति। तदर्थं त्रयाणां भूतानां सृष्टिः उक्ता। अतः आकाशवायोः त्रिवृत्करणे प्रवेशाभावात् तत्र आकाशवायोः सृष्टिः छान्दोग्योपनिषदि नोक्ता। अतः भाष्यकारैरपि तथैव कृतम्। यदि इदम् अधिकरणम् अर्थात् वियतः उत्पत्तिः अग्रे न साध्यते इति कृत्वा चिन्तया यदा वयं प्रवर्तामहे तदानीम् एवं वक्तुं शक्यते छान्दोग्योपनिषदि आकाशवायोः सृष्टिः अनुक्ता चेत् तत्त्यागः न दोषाय। कुतः? यतः तत्र त्रिवृत्करणं निरूपणीयं वर्तते। तेन अयमपि न्यायः व्युत्पादितः भवति यत् यस्मिन् प्रकरणे यः विषयः निरूप्यते तत्सम्बद्धाः एव विषयाः तत्र उच्यन्ते, तावता तत्सम्बद्धाः अन्ये विषयाः यदि नोक्ताः तर्हि तेषां प्रतिषेधः अनेन क्रियते इति न। छान्दोग्योपनिषदि त्रयाणां भूतानां सृष्टिरुक्ता, आकाशवायोः सृष्टिः नास्ति इति तेन नोक्तं, तया छान्दोग्यश्रुत्या नोक्तम्। अतः तयोः त्यागः न दोषाय इति भामतीकारैः उक्तम्। एवं कल्पतरौ वा परिमले वा अयम् अंशः विस्तरेण वर्णितः। किन्तु अत्र कल्पतरुकाराः इमं प्रसङ्गम् आनीय त्रिवृत्करणे निरूपणीये त्रयाणां भूतानां सृष्टिः इति इमं विषयं स्वीकृत्य किं त्रिवृत्करणं कीदृशं, त्रिवृत्करणमेव वा पञ्चीकरणमिति यथा ग्रन्थान्तरे प्रसिद्धं पञ्चीकरणम् अभिप्रेतं वा श्रुतेः इति विचार्य ते कल्पतरुकाराः पञ्चीकरणं निराकुर्वन्ति। तत्र रमणीयाः श्लोकाः तैः रचिताः। वयं पश्यामः भामतीकाराणामपि इयं शैली कश्चन असाधारणः विषयः यदा उपस्थाप्यते तदा श्लोकाः विरच्यन्ते भामत्याम् एवं अत्रापि परिमले वा भवतु कल्पतरौ वा भवतु श्लोकाः भवन्ति। तत्र एवं श्लोकाः सन्ति। सम्प्रदायाध्वना पञ्चीकरणं यद्यपि स्थितं तथापि युक्तियुक्तत्वात् वाचस्पतिमतं शुभम्। यद्यपि सम्प्रदाये पञ्चीकरणमेव प्रसिद्धं वर्तते तथापि तत्र भामतीकारैः त्रिवृत्करणम् इति यः शब्दः उपरि प्रयुक्तः तं शब्दमादाय अर्थं विचारयामश्चेत् त्रिवृत्करणं भामतीकाराणाम् अभिप्रेतं तदेव युक्तियुक्तं पञ्चीकरणापेक्षया। का युक्तिः इति चेत् पृथिव्यवन अनलात्मत्वं गगने पवने च चेत् रूपवत्वमहत्वाभ्यां चाक्षुषत्वं प्रसज्यते। यदि पञ्चीकरणं स्वीकुर्मः, पञ्चीकरणे सति सर्वेषां भूतांशानां सर्वत्र गमनात् पञ्चापि भूतानि पञ्चात्मकानि भवन्ति। तदानीम् आकाशोऽपि पञ्चात्मकः, वायुरपि पञ्चात्मकः। एवं सति पृथिव्यंशस्य सद्भावात् अर्थात् रूपस्यापि सद्भावात् आकाशस्यापि प्रत्यक्षत्वं स्यात्। रूपं महत्वञ्च चाक्षुषप्रत्यक्षे कारणं महत्वं वर्तते आकाशस्य, एवं रूपमपि उक्तरीत्या वर्तते। तर्हि आकाशस्यापि प्रत्यक्षत्वापत्तिः, एवं वायुरपि। यदि पञ्चीकरणं स्वीकुर्मः तर्हि अयं दोषः आयाति। तत्र एवं समाधानं भवितुमर्हति वा इति चिन्तयामः। अर्धभूयस्त्वतः क्षित्याद्यविभावनकल्पने व्यवहारपथा प्राप्ता मुधा पञ्चीकृतिर्भवेत्। एवं समाधानमत्र वक्तुं शक्यते वा इति चिन्तनीयम्। आकाशस्य वायोर्वा पृथिव्यंशसद्भावेपि अर्धांशेन आकाश एव वर्तते, एवं वायुरेव वर्तते। अतः आकाशांशस्य भूयस्त्वात् तत्र प्रत्यक्षत्वं न भवति आकाशस्य वायोर्वा इति यदि उच्यते तेन
तत्र विद्यमानः अपि पृथिवीभागः न विभाव्यते, अतः प्रत्यक्षज्ञानं न भवति आकाशस्य इति यदि उच्यते तर्हि एवं चेत् पञ्चीकरणस्य कः उपयोगः? पञ्चीकरणानन्तरमपि तथैव स्थितिरस्ति चेत् आकाशस्य वायोर्वा, तर्हि पञ्चीकरणेन किं साधितम्? तदा पुनः एवं शङ्का जायेत, अनपेक्षफलं वेदसिद्धेत्येषा इष्यते यदि, अर्थात् फलं किमपि भवति इत्येतस्मात् हेतोः पञ्चीकरणं नोच्यते, किन्तु श्रुतं पञ्चीकरणं श्रुतम्, अतः तथैव अङ्गीकर्तव्यम् इति यदि उच्यते तर्हि पञ्चीकरणं न श्रुतम्। त्रिवृत्कृति श्रुता पञ्चीकृतिर्न क्वचन श्रुता, कुत्रापि श्रुतौ पञ्चीकरणं न श्रुतम्। अतः इमे पञ्चीकरणम् उक्तरीत्या निराकुर्वन्ति। एतदेव ग्रन्थे अत्र सिद्धान्तबिन्दौ अष्टमश्लोकस्य व्याख्याने अयं विषयः उक्तः। अनन्तरं ते वेदधिकरणन्यायेनैव निराकृताः इति निराकरणम् आरब्धम् सिद्धान्तबिन्दुग्रन्थे। तत्र तथा हि तैत्तरीयके तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः इत्यादि श्रुतेः छान्दोग्ये च त्रयाणां तेजोबन्नानां सृष्टिश्रवणेऽपि द्वयोरुपसंहारः। छान्दोग्ये त्रयाणां भूतानां सृष्टिः श्रुता, तथापि तैत्तरीयके पञ्चानामपि उत्पत्तिः श्रुता। अतः तत्र तयोरपि उपसंहारः, अयमेव गुणोपसंहारः इत्युच्यते। वियत्पादे अयं न्यायः अनुसृतः, पुनश्च तृतीयाध्यायस्य तृतीयपादे विस्तरेण अस्य न्यायस्य उपयोगः कृतः। अतः तत्र आकाशवायोः सृष्टिः स्वीकृता। यदि छान्दोग्योपनिषदि प्रथमं तेजसः सृष्टिः श्रुता इत्येतस्मात् हेतोः आकाशवायोः सृष्टिः परित्यज्यते, तर्हि एतदयुक्तं, यतः आकाशवायोः सृष्ट्यनन्तरं तेजसः सृष्टिः इति स्वीकारे तेजसः कश्चन धर्मः, प्राथम्यरूपधर्मः गतो भवति। एतद्रक्षणाय यदि आकाशवायोः सृष्टिरेव न स्वीक्रियते तर्हि धर्मिणः आकाशस्य वा वायोर्वा त्यागः भवति। अनयोर्मध्ये किं धर्मस्य त्यागः युक्तः उत धर्मिणः इति चेत् धर्मस्य त्यागः एव युक्तः। अत एव वेदं कृत्वा वेदिं करोति इत्यत्र मीमांसायां क्षुत आचामेत् इति स्मृतिः वर्तते इति कारणात् तत्र क्रमस्य त्यागः कृतः। वेदकरणानन्तरं क्षुते सति आचमनं कृत्वा अग्रे वेदिं करोति, तावता क्रमः अन्यथा भवति। अस्य क्रमस्य रक्षणाय यदि आचमनं नाम आचमनविधायिनी या स्मृतिर्वर्तते तां त्यजामश्चेत् तर्हि आचमनरूपस्य धर्मिणः एव त्यागः भवति इति युक्तिः तत्र प्रदर्शिता। अनन्तरं तत्रैव ग्रन्थे अन्यः हेतुः उक्तः। तेजः प्राथम्य पदार्थ धर्मापेक्षया आकाशवायु पदार्थयोर्बलीयस्त्वादित्युक्त्वा छान्दोग्ये च एकविज्ञानेन सर्वविज्ञान प्रतिज्ञानात् आकाशवायोः अचेतनयोः ब्रह्म कार्यत्वस्य अवश्यवाच्यत्वात्। अयमंशः इदानीं मया उक्तः। आकाशवायोः सृष्टिः यदि न स्वीक्रियते तर्हि एकविज्ञानेन सर्वविज्ञानम् इति प्रतिज्ञायाः उपपादनं न सम्भवति। प्रकारान्तरेण कथञ्चित् सम्भवति इति वक्तुं शक्येत। यथा इदानीं ब्रह्मभिन्नानामपि अनादिपदार्थानाम् अविद्यादीनां सृष्टिः न स्वीक्रियते, तेषां सृष्टेः अभावेपि प्रतिज्ञा न विरुध्यते। एवम् आकाशस्यापि भवतु इति एवं शङ्का तु न कार्या। कुतः? तेषाम् अनादिपदार्थानां सृष्टिः न श्रुता, आकाशस्य तु सृष्टिः श्रुता। अतः सा सृष्टिः तथैव स्वीकर्तव्या। एवमुक्त्वा अग्रे त्रिवृतमेवेति मतकल्पनायां वाक्यभेदप्रसङ्गः। अयं विषयः भाष्यकारैः वेदधिकरणेऽपि उक्तः। छान्दोग्योपनिषदि
भूतत्रयस्य सृष्टिरुक्ता तावता भूतत्रयस्यैव सृष्टिः भवति इति तु नोक्तम्। तेन आकाशवायोः सृष्टिः यथा संगृह्यते एवं अयं न्यायः पञ्चीकरणेऽपि समानः। अर्थात् तत्र किं कृतं, छान्दोग्यश्रुत्या त्रिवृत्करणं श्रावितं, त्रयाणां भूतानां सृष्टिः तथैव त्रिवृत्करणं, तावता पञ्चीकरणं न निराकृतं। सा एकैव श्रुतिः उभयं तु कार्यं कर्तुं न शक्नोति। एकैव श्रुतिः त्रिवृत्करणं प्रतिपादयति तथैव पञ्चीकरणं निषेधति इति अर्थद्वयकल्पने वाक्यभेदप्रसङ्गः। तस्मात् त्रिवृतमेव इति मतकल्पनायां वाक्यभेदप्रसङ्गः त्रिवृत्कुर्वत उपदेशादिति सूत्रं तु अनुवादकत्वात् न पञ्चीकरणं न्यायसिद्धं बाधितुम् उत्सहते। सूत्रकारेण तर्हि संज्ञामूर्तिक्लृप्तिस्तु त्रिवृत्कुर्वत उपदेशात् इत्यस्मिन् सूत्रे त्रिवृत्कुर्वतः इति पदप्रयोगः कुतः कृतः? यदि पञ्चीकरणमपि वर्तते तत्र इमे समाधानं वदन्ति, श्रुतौ त्रिवृत्करणं नाम छान्दोग्यश्रुतौ त्रिवृत्करणं श्रुतम्, अतः तस्यैव अनुवादः सूत्रकारेण कृतः, तावता पञ्चीकरणं सूत्रकार्यैरपि न निषिद्धम्। अनन्तरं मेलनप्रतीतिश्च शरीरादौ पञ्चानाम् अविशिष्टैव। प्रतीतिः यथा इतरेषु भूतेषु इतरे गुणाः प्रतीयन्ते एवं आकाशस्यापि प्रतीतिः उपपादनीया अस्ति। वायौ इदानीं पृथिव्यां शब्दः इति स्वीकुर्मः। पृथिव्यां शब्दः कुतः इति चेत् शब्दगुणकम् आकाशं, तथा न पृथिव्यामपि शब्दः वर्तते। पञ्चीकरणे सति आकाशगुणोऽपि शब्दः पृथिव्याम् आयाति इति। एवं आकाशस्यापि तत्र प्रत्यक्षत्वं वक्तव्यम् इति। अस्मिन् विषये पुनः चिन्तयामः, प्रत्यक्षत्वं कथं सम्भवति इति, किन्तु प्रतीतिबलात् स्वीकर्तव्यम् इति एते वदन्ति। अनन्तरम् अपरः हेतुः तत्र उक्तः, तस्यामेव उपनिषदि अग्रे गत्वा एवं छान्दोग्योपनिषदि श्रूयते, यद् विज्ञातमिवाभूदेतासामेव भूतानां तत्समात् इति विदान् चक्रुः इति वर्तते। अर्थात् त्रिवृत्करणम् उक्त्वा यदग्ने रोहितं रूपं तेजसस्तद्रूपम् इत्यादिकम् उक्त्वा अन्यदपि यद् विज्ञातुं यत् रूपवत् इति उपनिषदि एव उक्तम्। अतः तत्र आकाशवायोरपि अयं न्यायः समानः। यद्वस्तु रूपत्रयवत्वेन विशेषतः न विज्ञायते तदपि एतेषां तेजोबन्नानां समुदायः इति तत्र उक्तम्। तत्र एतासामेव इति वर्तते। यद्विज्ञातमिवाभूदेतासामेव इति एवकारः वर्तते। एवकारेण आकाशवायोः व्यावृत्तिस्तु न क्रियते, तत्र अन्ययोगव्यवच्छेदः नास्ति, किन्तु यद्यद्वर्तते तत्सर्वं रूपं स्वीकृत्य वदामश्चेत् एतेषामेव तेजोबन्नानामेव तद्रूपम् इति तत्र यद् विज्ञातमिवाभूदिति शब्देन लभ्यते। अतः आकाशस्यापि पञ्चीकरणं स्वीकर्तव्यम्, आकाशस्यापि आकाशवायोश्च तत्र प्रवेशः अस्ति इति एते साधयन्ति। किन्तु इतः परम् इदमपि विचारणीयं, तर्हि किम् आकाशे रूपम् अस्ति वा, आकाशं प्रत्यक्षं भवति वा इत्येतदपि विचारणीयमस्ति। अतः पञ्चीकरणं तु अङ्गीकृतं। तदा तत्र इदमपि एकं वक्तव्यमस्ति, ग्रन्थे एव इदं दर्शितं, पञ्चीकृत पञ्चमहाभूतानि इति भाष्यकारवचनमिति उक्तम्। अर्थात् इदं कुत्र आयाति, पञ्चीकरणमिति भगवत्पादैः विरचितः कश्चन ग्रन्थः
यस्य पारायणं सन्यासिना प्रतिदिनं भवति तदुपरि पञ्चीकरणवार्तिकमिति सुरेश्वराचार्याणां व्याख्यानमस्ति। तस्मिन् ग्रन्थे इदं वचनमस्ति। किं वचनं? पञ्चीकृत पञ्चमहाभूतानि विराट् इति। अत्र स्फुटं भाष्यकारैरेव नाम भगवत्पादैरेव पञ्चीकृत पञ्चमहाभूतानि इत्युक्तं। तर्हि पञ्चीकरणे को विवादः इति एते पृच्छन्ति। किन्तु इदानीं विचारणीयं, किम् आकाशे तर्हि पञ्चीकरणे सति रूपमस्ति वा, आकाशोऽपि प्रत्यक्षः भवति वा इति चेत् तत्र एवमुच्यते, पञ्चीकरणे सत्यपि आकाशे रूपम् अस्ति इति तु नोच्यते। आकाशं तु निरूपम्। तर्हि पञ्चीकरणेन किं, कुतः रूपं नायाति पञ्चीकरणे सति आकाशे इति चेत् पञ्चीकरणप्रक्रियया अपि कश्चन नूतनः अविद्यमानः गुणः नायाति, किन्तु पञ्चीकरणात् प्राक् यः गुणः तत्र आसीत् सः पश्चात् व्यवहारविषयो भवति। व्यवहारविषयः भवति इत्युक्तौ भोग्यत्वम् आपद्यते। तदानीम् आकाशे तु प्राक् शब्दं विहाय अन्यः गुणः नासीत्। तर्हि पञ्चीकरणानन्तरमपि किं जायते? रूपस्य व्यवहारविषयता आयाति, न तु इतरे गुणाः रूपादयः तत्र आयान्ति। तत्र यदा आकाशादीनि भूतानि क्रमेण उत्पद्यन्ते, अयमपि विशेषः द्रष्टव्यः। आकाशादीनि भूतानि उत्तरोत्तरं कारणानि भवन्ति, आकाशाद्वायुः वायोरग्निः इत्येवं। तदा पृथिवीपर्यन्तं यदा उत्पत्तिर्जाता, आकाशे शब्दः, वायौ शब्दस्पर्शौ, एवं तेजसी शब्दस्पर्शरूपाणि, अनन्तरम् अप्सु शब्दस्पर्शरूपरसाः, पृथिव्यां शब्दस्पर्शरूपरसगन्धाः, एवं गुणाः भवन्ति। कुतः एवं? पृथिव्यां पञ्चगुणाः सन्ति, आकाशे तु शब्द एव इति चेत् आकाशः इतरेषां भूतानां कारणं, वायुवादीनाम्, एवं वायुरपि उत्तरेषां भूतानां कारणं। कारणत्वात् कारणे विद्यमानः सः गुणः उत्तरोत्तरं कार्येषु संक्रामति। एवञ्च यदा पृथिवी उत्पन्ना तदा तस्य तु इतराणि 4 भूतान्यपि कारणानि। अतः पृथिव्याः असाधारणः गुणः गन्धः, इतरेषाम् उपादानभूतानां ये गुणाः 4 शब्दस्पर्शरूपरसाः तेऽपि आयान्ति। अतः पृथिवी पञ्चगुणा भवति। आकाशस्य तु एवं प्रसक्तिर्नास्ति। पृथिव्याः आकाशः उत्पन्नः, तत्र विद्यमानं रूपं वा गन्धो वा अत्र आयाति इति न। अयम् अर्थः सर्ववेदान्तसिद्धान्तसारसङ्ग्रहः इति भगवत्पादानामेव अन्यः कश्चन प्रकरणग्रन्थः अस्ति। तत्र स्फुटं श्लोकैः निरूपितः। श्लोकानेव पठामि, सुलभाः सन्ति। संयोज्य स्थूलतां यान्ति व्योमादीनि यथाक्रमम् अमुष्य पञ्चीकरणस्याप्रामाण्यं न शङ्क्यताम्। उपलक्षणमस्यापि तत्त्रिवृत्करणश्रुतिः पञ्चानामपि भूतानां श्रूयतेऽन्यत्र संभवः। ततः प्रामाणिकं पञ्चीकरणं मन्यतां बुधैः प्रत्यक्षादिविरोधस्यादन्यथा क्रियते यदि। आकाशवायोर्धर्मस्तु वह्न्यादौ उपलभ्यते यथा तथा काशवायोर्नाग्न्यादेर्धर्म ईक्षते। एवम् अग्रे तत् गतमस्ति, अर्थस्तु इदानीं प्रागेव उक्तः। तर्हि आकाशः कथं प्रत्यक्षः भवति न वा इति चेत्, आकाशः प्रत्यक्षः इति वेदान्तमते स्थित्वा वक्तुं शक्नुमः। कुतः? रूपं कारणं खलु, रूपं विना कथं प्रत्यक्षज्ञानम् इति चेत् तथा नियमः नास्ति। वयं परिभाषायाम् आदावेव पश्यामः, निरूपस्यापि कालस्य इन्द्रियवेद्यत्वाभ्युपगमेन इत्यादिना कालस्य प्रत्यक्षत्वम् उक्तम्। प्रतीतिबलात्, यतः इदानीं घटः इति प्रतीतिबलात् इदानीम् अस्मिन् काले इति कालस्य प्रत्यक्षविषयता। एवमेव इह आकाशे बलाकाः इत्यादि प्रतीत्या आकाशस्यापि प्रत्यक्षत्वं स्वीकर्तुं युक्तम्।
तत्र द्रव्यप्रत्यक्षे रूपं कारणम् इत्यादि यः नियमः सः काल आकाशयोः इतरेषु कालाकाशो त्यक्त्वा इतरेषु द्रव्येषु वक्तव्यः। कालम् आकाशं च विहाय इतरत्र प्रत्यक्षज्ञाने रूपं कारणम्। तत्र आकाशः कथं प्रत्यक्ष इत्यत्रापि यदि पुनः अन्तः गच्छामः तत्र मतभेदः वर्तते। उक्तरीत्या चाक्षुषं प्रत्यक्षम् उपपादयितुं शक्यम्, अथवा साक्षिप्रत्यक्षज्ञानं भवतु आकाशस्य। आकाशोऽपि साक्षिप्रत्यक्षः। यथा अन्तःकरणतद्धर्माः अज्ञानम् एते साक्षिवेद्याः, तद्वदाकाशोऽपि साक्षिप्रत्यक्षविषयः। चक्षुरिन्द्रियस्य प्रवृत्तौ आकाशस्य प्रत्यक्षज्ञानम् इति अन्वयव्यतिरेकौ यौ भवतः तयोः परम्परया उपयोगः। अत एव अन्धस्य प्रत्यक्षज्ञानम् आकाशस्य प्रत्यक्षज्ञानं न जायते। कुतः? तत्र चक्षुरिन्द्रियस्य प्रवृत्तिः तदभावः इति अन्वयव्यतिरेकौ न भवतः। अतः वेदान्तरीत्या द्वेधा आकाशस्य प्रत्यक्षज्ञानं वक्तुं शक्यम्। भाष्ये किमुक्तमिति पुनः छान्दोग्यभाष्ये यदि वयं पश्यामः तत्र भाष्येऽपि अयं विषयः स्पृष्टः वर्तते। ननु वायुवन्तरिक्षे तु अत्रिवृत्कृते तेजः प्रभृतिषु अनन्तर्भूतत्वादवशिष्येते। एवं गन्धरसशब्दस्पर्शाश्च अवशिष्टा इति कथं सता विज्ञातेन सर्वमन्यद्विज्ञातम् अविज्ञातं विज्ञातं भवेत् इति आशंकामुत्थाप्य अग्रे उच्यते नैष दोषः रूपवद्द्रव्ये सर्वस्य दर्शनात्। कथं? तेजसि तावद् रूपवती शब्दस्पर्शयोरपि उपलम्भात् वायुवन्तरिक्षयोः तत्र स्पर्शशब्दगुणवतोः सद्भावः अनुमीयते। त्रिवृत्करणं यदा उक्तं तत्र वायुवाकाशयोरपि अन्तर्भावः वक्तुं शक्यः, तथा मन्यते श्रुतिः। कुतः? तेजसि तावद् रूपवती शब्दस्पर्शयोरपि उपलम्भात्। रूपवत् तेजः तस्य सृष्टिः उक्ता, त्रिवृत्करणञ्च उक्तं। तस्मिन् तेजसि शब्दः स्पर्शः एतदुभयमपि वर्तते। तत्र शब्दगुणः आकाशः, एवं स्पर्शगुणः वायुः। अतः तेजसि अनयोः शब्दस्पर्शयोः विद्यमानत्वात् तेजसः ग्रहणेनैव तयोरपि ग्रहणं कृतम् इति मन्यते श्रुतिः इति उक्त्वा अनन्तरम् अग्रे पक्षान्तरमुच्यते। अथवा रूपवतामपि त्रिवृत्करणं प्रदर्शनार्थमेव मन्यते श्रुतिः। यथा तु त्रिवृत्कृते त्रीणि रूपाणि इत्येव सत्यं, तथा पञ्चीकरणेऽपि समानो न्यायः। अत्र भाष्यकारैरेव पञ्चीकरणमिति शब्दः प्रयुक्तः। अन्यस्मिन् प्रकरणग्रन्थे वर्तते इति तु भवतु नाम, प्रस्थानत्रय भाष्यान्तर्गते अत्रैव छान्दोग्ये भाष्ये भाष्यकारैरेव पञ्चीकरणेऽपि समानो न्यायः इति उक्तम्। अतः आकाश वायोरपि सृष्टिरस्ति, पञ्चीकरणञ्च भवति, तथा च पञ्चीकृतम् अपञ्चीकृतं सर्वमपि ब्रह्मणः उत्पन्नम्। अतः उपादानभूतस्य ब्रह्मणः विज्ञाने सति सर्वमन्यत् कार्यजातं विज्ञातं भवति इति अनेन ज्ञायते। अन्यदपि प्रमाणं पञ्चीकरणे एतत् प्रश्नोपनिषदि वर्तते। प्रश्नोपनिषदि चतुर्थे प्रश्ने एवं श्रुतिः तत्र सर्वम् आत्मनि सम्प्रतिष्ठते इति निरूपणावसरे पृथिवी च पृथिवी मात्रा च, आपश्च आपो मात्रा च, तेजश्च तेजो मात्रा च, वायुश्च वायुमात्रा च, आकाशश्च आकाशमात्रा च इति वर्तते। किमर्थमेवं श्रुतिः उदाहृता? यदि पञ्चीकरणं न स्यात् तर्हि पृथिवी च पृथिवी मात्रा इति कुतः उच्यते? एका अपञ्चीकृता पृथिवी, एका पञ्चीकृता। तद्वदेव अग्रे आकाशश्च आकाशमात्रा च इति श्रूयते। तर्हि कुतः एवम् उच्यते? एकः अपञ्चीकृतः आकाशः, अपरः पञ्चीकृतः इति शब्दद्वयस्यापि सार्थक्यं भवति। एवञ्च एतावता किम् आगतम् इत्युक्तौ पञ्चीकरणं सम्प्रदायाध्वना स्थितम्। तत्र त्रिवृत्करणश्रुतिः पञ्चीकरणस्य
उपलक्षणार्थ इति बहुषु ग्रन्थेषु दृश्यते। किन्तु इदमपि अत्र विचारणीयं, भामती प्रस्थाने स्थित्वा यदा विचारयामः, इदं पञ्चीकरणम् अङ्गीकर्तुं न शक्यते। अतः अत्रापि युक्तयः सन्ति, काश्चन पूर्वमुक्ताः कल्पतरुश्लोके सन्ति, किन्तु अन्याः युक्तयः अस्माभिः चिन्तयितुं शक्याः। त्रिवृत्करणं साक्षात् श्रूयते, पञ्चीकरणं साक्षात् न श्रूयते। एकं। द्वितीयमुच्यते सूत्रकारः। सूत्रकारेण संज्ञामूर्तिक्लृप्तिस्तु त्रिवृत्कुर्वत उपदेशात् इति त्रिवृत्कुर्वतः इति पदं स्वीकृतं। तद् उपलक्षणार्थम् इति यदि स्यात् भाष्ये वा तस्य वर्णनम् अर्थस्य वर्णनम् अभविष्यत्, तत्तु नास्ति। तत्रापि भाष्यकारैः सूत्रकारेण त्रिवृत्कृत इति उक्तम्। एतत् पञ्चीकरणस्य उपलक्षणं, पञ्चीकुर्वतः इति वक्तव्यम् इति तु नोक्तम्। पुनश्च भाष्यकारैरपि तदन्तरप्रतिपत्त्यधिकरणे एकं सूत्रमस्ति, त्र्यात्मकत्वात्तु भूयस्त्वात् इति। तत्र त्र्यात्मक इति पदस्य अनेकधा व्याख्यानं कृतम्। एकं व्याख्यानं भवति त्र्यात्मिका ह्यापः त्रिवृत्करणश्रुतेः इत्युक्तं भाष्ये। आपः त्र्यात्मिकाः भवन्ति त्रिवृत्करणश्रुतेः इति अपां त्र्यात्मकत्वम् उक्तम्। तत्रापि पञ्चात्मकत्वं नोक्तम्। अन्यच्च ज्योतिरधिकरणम्। ज्योतिरधिकरणे प्रथमाध्याये एव तत्र यदतः परो दिवो ज्योतिर्दीप्यते इत्यादि श्रुतौ ज्योतिश्शब्देन किं निर्दिष्टं? किं भौतिकं ज्योतिः उत परं ब्रह्म इति संशय्य पूर्वपक्षः प्रापितः भौतिकं ज्योतिः। तदा तत्र कश्चन प्रश्नः कृतः, भौतिकं चेत् ज्योतिः तर्हि दिवः परम् इति किमर्थम् उच्यते? भौतिकं ज्योतिः सर्वत्र वर्तते, तर्हि द्विलोकादनन्तरम् इति सीमाकरणं कुतः इति प्रश्ने कृते एकदेशी एवम् आह, अस्तु तर्हि अत्रिवृत्कृतं तेजः। इदं भाष्यकाराणामेव वचनम्। अर्थात् भौतिकं ज्योतिः तेजः सर्वत्र वर्तते चेदपि यदतः परो दिवो ज्योतिर्दीप्यते इत्यत्र ज्योतिश्शब्देन यद् ज्योतिरुच्यते तत् अत्रिवृत्कृतं ज्योतिः। अत्रिवृत्कृतम् इत्युक्तम् अपञ्चीकृतम् इति भाष्यकारैः नोक्तम्। अत्र भाष्यकाराः स्वतन्त्राः, अर्थात् सूत्रे इदं पदं नास्ति, तथापि भाष्यकारैः तत्र अत्रिवृत्कृतं तेजः दिवः परः इति श्रुतौ निर्दिष्टम् इति वदन्ति। तस्य सिद्धान्तः तत्र अग्रे आगमिष्यति, किन्तु अस्माभिः इदं तत्र विचारणीयम्। अत्रिवृत्कृतम् इत्येव प्रतिपाद्यते प्राचीनेषु वा अर्वाचीनेषु वा ग्रन्थेषु। तत्र त्रिवृत्करणं न निराक्रियते। त्रिवृत्करणम् उक्त्वा त्रिवृत्करणे एवं पञ्चीकरणे तु एवम् इत्येवमुच्यते। तत्र अद्वैतसिद्धिग्रन्थेऽपि क्वचित् आकाशस्य निरूपत्व प्रतिपादनावसरे इदम् उक्तम्। एवं तत्र विषयः अस्ति, त्रिवृत्करणपक्षे दोषाभावात्। अर्थात् आकाशे रूपं कुतो न प्रसज्यते इत्युक्तौ त्रिवृत्करणे सति आकाशस्य त्रिवृत्करणस्वीकारे तत्र आकाशस्य प्रवेशः नास्ति, आकाशे रूपं नायाति इति उक्त्वा पञ्चीकरणपक्षे इति अग्रे गतम्। अथवा भवतु पञ्चीकरणं, पञ्चीकरणे सति कथं रूपम् आकाशे नायाति इति प्रागुक्तं, किन्तु त्रिवृत्करणं न निराकृतम्। एवं दृश्यमाने भामती प्रस्थाने इदं पञ्चीकरणं न सम्मतम्। अग्रे गत्वापि वयं यदा अपयदीक्षितानां ग्रन्थेषु परिमले वर्तते इति प्रागुक्तं, न्यायरक्षामणौ जन्माद्यधिकरणे जगत्कारणं
किम् इति विचारयन्तः ग्रन्थकार आहुः प्रथमतः पूर्वपक्षः भवति हिरण्यगर्भ एव जगत्कारणं न तु परं ब्रह्म। पूर्वपक्षः। सिद्धान्तः उच्यते परं ब्रह्मैव जगत्कारणं। तत्र अपै दीक्षितैः श्लोकाः रचिताः भूतानि भौतिकं चाण्डं निर्मायेदमनन्तरम् इति श्लोकाः अग्रे गच्छन्ति। तेषां श्लोकानाम् अर्थः यदा स्वयं तैरेव वर्ण्यते तदा उक्तं परमेश्वरः प्रथमं वियदादीनि भूतानि सृष्ट्वा तत्त्रिवृत्करणानन्तरं तैरण्डं निर्माय तन्मध्ये हिरण्यगर्भं निर्ममे। अत्र दीक्षितैः किं कृतं वियदादीनां भूतानां सृष्टिः उक्ता स्वीकृता। वियदादीनि भूतानि सृष्ट्वा इत्युक्त्वापि अग्रे वदन्ति तत्त्रिवृत्करणानन्तरं पञ्चीकरणं नोक्तम्। वियदादीनां पञ्चानां सृष्टिः उक्ता किन्तु पञ्चीकरणं नोक्तं तत्त्रिवृत्करणानन्तरं। जागरूकतया पदानि प्रयुञ्जते अपि दीक्षिताः तैरपि एवं पदप्रयोगः कृतः। अतः एतत् सर्वं समाकलय्य विचारयामश्चेत् भामती प्रस्थानरीत्या पञ्चीकरणम् अङ्गीकर्तुं न शक्यते किन्तु त्रिवृत्करणमेव। तर्हि तद्वा एतद्वानयोर्मध्ये किं युक्तम् इत्युक्तौ अनेकेषु विषयेषु भामती प्रस्थाने एवं विवरणप्रस्थाने च मतभेदः दृश्यते। भामती मते स्थित्वा इदम् एवमेव इति वक्तव्यम्। अयञ्च भेदः अथवा अत्र विरोधः तथा महान्तं विरोधं न जनयति। उभयत्रापि तात्पर्यं कुत्र त्रिवृत्करणं वा भवतु पञ्चीकरणं वा जगत् सृष्टिश्रुतीनां स्वार्थे तात्पर्यं नास्ति इति भाष्यकारैः बहुत्र उच्यते। सृष्टिश्रुतीनां स्वार्थे तात्पर्यं नास्ति, अतः पञ्चीकरणम् इति उच्यते। तदपि पञ्चीकरणं परमेश्वरेण क्रियते। त्रिवृत्करणं चेत् तदपि परमेश्वरेण क्रियते। तर्हि एकमेव तत् परं ब्रह्म अस्य सर्वस्यापि जगतः कारणं कारणत्वादेव तस्य ब्रह्मणः ज्ञाने सति सर्वमन्यद् विज्ञायते इत्यस्मिन् अंशे तु कस्यापि विमतिः नास्ति। अतः अस्माभिः एवं ग्रन्थभेदेन ग्रन्थकारभेदेन त्रिवृत्करणं पञ्चीकरणं च विविच्य ज्ञातव्यम्। अयञ्च विषयः किञ्चिदिव अत्र सिद्धान्तबिन्दुग्रन्थे वर्तते। मया कः विषयः प्रस्तोतव्यः इति विचार्यमाणे इदं मम मनसि आगतम्। अयं कश्चन विषयः वर्तते, अत्र इमं विषयं यथाशक्ति उपस्थापयामः इति। सिद्धान्तबिन्दुग्रन्थेपि अयं विषयः अस्ति इति कारणात् इदमेव स्वीकृतम्। अनन्तरम् उपसंहारे एतावदेव वक्तुम् इच्छामि। सारस्वत अध्ययन ग्रन्थाध्ययनमालायाम् अयम् उत्तमः ग्रन्थः स्वीकृतः, मधुसूदनसरस्वती श्रीचरणानां ग्रन्थः। विषयास्तु शास्त्रग्रन्थेषु भवन्ति, ते विषयाः न केवलम् अस्माभिः पठनीयाः अपि तु विचारणीयाः। ग्रन्थे एतावदस्ति अतः अस्य एतावान् अर्थः इत्येव न। इको एणचि एकस्थाने एण् स्यादचि संहितायां विषये इति न। तदग्रे अस्माभिः विचारः कर्तव्यः। विचारस्य महान् अवसरः वर्तते। यथा इदानीम् अस्मिन् विषये उक्तम्, एवं बहवो हि विषयाः मधुसूदनसरस्वती श्रीचरणानां ग्रन्थानेव स्वीकृत्य विचारयामश्चेत् बहुत्र तथा विचारयोग्याः विषयाः आयान्ति। ते भक्तेः माहात्म्यं तथा वदन्ति, भक्त्या एव मोक्षः लभ्यत इव, नाम तथा तेषाम् अभिमतम् इव प्रतीयते। तथा भगवद्भक्तिरसायने वा अथवा मधुसूदन्यां वा दृश्यते। तर्हि कथं ज्ञानादेव तु कैवल्यम्। एवं गीताभाष्यं पश्यामश्चेत् भाष्यस्य एवं मधुसूदनी टीकायाश्च नैकत्र भेदोऽपि लक्ष्यते। यः अर्थः मधुसूदन्याम् उक्तः सः भाष्ये नोक्तः अथवा भाष्य असम्मत इव भाति। तर्हि किमर्थं मधुसूदनसरस्वती श्रीचरणैः एवमुक्तम्। एवं विषयाः विचारणीयाः भवन्ति। ते वदन्ति कृष्णात् परं निर्विशेषे ब्रह्मणि मनः निधायापि निर्विशेषब्रह्मप्रतिपादकाः सन्तोऽपि कृष्णात् परं किमपि तत्त्वमहं न जाने इत्येव वदन्ति। तर्हि मधुसूदनसरस्वती श्रीचरणानां हृदयं किं, तेषां ग्रन्थेषु एवं भाष्येषु च यः भेदः लक्ष्यते तस्य कथं परिहारः, किं तत्र निहितम् इति एवं रीत्या ग्रन्थेषु अन्तः गत्वा अस्माभिः विचारणीयं।
विचारः कर्तव्यः तदेव विचारे कृते केवलं वयं तु इदानीं विचारं विना अन्यत् कर्तुं न शक्नुमः तत्र वेदेषु कर्तुं शक्नुमः अतः विचारे कृते यदधीतं तत् स्थिरं भवति अस्मात् अस्य ग्रन्थस्य अध्ययनमपि अस्माकं कृते इतोपि विचारे प्रवर्तनार्थम् अवसरं प्रयच्छतु इति अहं भावये पुनश्च ये विद्वांसः अत्र एतावत्पर्यन्तम् इमं ग्रन्थं पाठितवन्तः सन्ति ते सर्वेपि अभिनन्दनीयाः वेदविज्ञानगुरुकुले वा शोधसंस्थाने वा इदं वयं पश्यामः अद्य ते छात्राः भवन्ति श्वः ते अध्यापकाः भवन्ति तत् कुतः तादृशम् अध्ययनं तैः कृतम् अद्य यः छात्रः सः श्वः आचार्यः तथा दृढतया तैः अध्ययनं क्रियमाणं वर्तते अत एव एतादृश ग्रन्थमालाः अन्ये वा कार्यक्रमाः भवन्ति समाजोऽपि तेन लाभान्वितः भवति इदमेव समाजे सर्वैः अन्ततः प्राप्तव्यं वेदान्ततत्त्वम् अतः दर्शनानि सन्तु बहूनि अत्रैव अस्मिन्नेव ग्रन्थे यथा उक्तं दर्शनेषु दर्शनीयतमं दर्शनं वेदान्तदर्शनम् इदं पारमार्थिकं सत्यं पारमार्थिकं ब्रह्म पारमार्थिक ब्रह्म प्रतिपादकम् इदं वेदान्तदर्शनमपि तादृशं यस्य अन्येन दर्शनेन सह तुलना कर्तुं न शक्यते तस्मात् एकम् उत्तमं कार्यं वेदविज्ञानशोधसंस्थानेन अत्र प्रवर्तितं वर्तते अतः अहं विशिष्य सर्वस्यापि निदानभूतानां कोटिमन्दिर रामचन्द्रभट्टवर्याणां चरणयोः प्रणामान् समर्पयामि तथैव गुरुकुलस्य प्राचार्याः डॉक्टर महाबलेश्वर भट्टाः एवं अन्ये च बहवः आचार्याः तत्र सन्ति कार्यरताः सन्ति ते सर्वेपि अभिनन्दनीयाः अभिवन्दनीयाः तेभ्यः सर्वेभ्यः सन्तु मदीयाः प्रणामाः अत्र अहम् अस्मिन् दिने आगत्य किञ्चित् भवतां पुरतः आभासीयमाध्यमेन प्रस्तुतवान् अस्मि एतदर्थम् अहं पुनरेकवारं संस्थायाः मुख्येभ्यः कार्यक्रमस्य आयोजकेभ्यः सर्वेभ्योऽपि अहं कार्तज्ञं निवेदयामि विरमामि नमो नमः भाष्याधिकरण न्यायपुरस्सरं भामती निबंध पर्यालोचनया च त्रिवृत्करण पंचीकरण विवेकः इति अपूर्वोऽयं विषयः निरूपितः आचार्यैः एवं अपूर्वः अयं विषयः अस्माभिः समधिगतः वर्तते एवं निरूपितवद्भ्यः आचार्येभ्यः धन्यवादाः सम्प्रति आचार्याः रामचन्द्रभट्टाः सम्प्रार्थ्यन्ते अध्यक्षवचसा अस्मान् अनुगृह्णन्तु इति एतावता निरन्तरं वेदान्तशास्त्र उपासकैः श्री गणेश भट्ट महोदयैः सरलतया बिन्दवः सिद्धान्तस्य बिन्दवः वेदांत सिद्धान्तस्य बिन्दवः प्रस्तुताः अतः श्रोतारः विपठिषवः छात्राः सर्वे सर्वाश्च विशेषेण उपकृता इत्येव मे मतिः। अत्र मधुसूदन सरस्वती गुरुमहोदयैः विशिष्टा शैलीरेखा आदृता। अहं वच्मि अस्माकं भारतीय दार्शनिक परंपरायां
बहूनां ग्रन्थाः न केवलं ते ग्रन्थाः ग्रन्थिरूपाः किन्तु अस्मान् ते निर्ग्रन्थि अवस्था पर्यन्तम् उन्नेतुं रचिताः। अतः बहूनि विधानानि तंत्राणि तत्र प्रयुक्तानि विषय प्रत्यायनार्थम्। सिद्धांत बिंदु ग्रंथोपि तादृशः। यतो हि दशश्लोकी अत्र प्राधान्येन स्वीकृता, तदाधारेण वेदांत प्रमेय जातं सर्वं सरलतया ग्रथयित्वा ग्रंथकृत स्वयं आनुभविक साधकः वेदांत शास्त्रे न केवलं तर्केषु कर्कशधीः किन्तु निर्विचार वैशारद्ये अध्यात्म प्रसादात् ऋतंभरा प्रज्ञाया उदेति तादृश प्रज्ञावन्तः विद्वांसः वादग्रन्थान् प्रणेषुः एवमेव पूज्य मधुसूदन सरस्वती प्रभृतयः। विषयः अयं नितान्तं चर्च्यते विज्ञानलोकेपि। इदानीं यः विषयः अत्र प्रस्तुतः श्रीभट्टमहोदयैः पंचीकरण विषये, तद्विषये मॉडर्न फिजिक्स मध्ये भी चर्चा अस्ति। कारणं तु ते पूर्वं भ्रान्ताः आकाशस्य विषये ईथर स्कै इत्यादि पदैः व्याख्यानानि कुर्वन्ति स्म। सद्यः काले एकः सिद्धान्तः प्रणीतः, तस्य नाम स्ट्रिंग थियरी इति। तत्र पेंड्रोस् इति एकः विज्ञानी, भौतविज्ञानस्य आधुनिकपक्षीयः, आधुनिकपक्षयो नाम आल्बर्ट ऐन्स्टीन् उत्तरकालीन विज्ञानवादी सः ब्रूते आकाशस्य मूर्तत्वमेव न तु अमूर्तत्वम् इति। सः वदति आकाशेपि स्पन्दाः भवन्ति। मुष्टिप्रहारः क्रियते चेत्, मुष्टिप्रहारः अत्र क्रियते चेत् सहस्रशः मैल् दूरे अपि तस्य प्रभावः मेजर् कर्तुं मापयितुं शक्यते इति सिद्धान्तं प्रणीतवान्, स्ट्रिंग थियरी। अर्थात् वेदांत विचारः इदानीं वैज्ञानिक पक्षेण उपबृंहणं प्राप्नोति। ते तु प्रयोगपक्षतया प्रयोगपक्षे निपुणाः तत्परतया विषयं प्रमापयन्ति, प्रस्तुवन्ति। यः विचारः वेदान्ते महत्त्वमेति कारणं तु श्रुति युक्ति अनुभूतिभिरेव वयं विचारं प्रस्तुमः। अनुभवावसानत्वमेव वेदान्तस्य सर्वदापि। अतः तेपि वदन्ति साइंस ऑफ कॉन्शियसनेस एव भविष्यतः कालस्य विज्ञानम् इति। अणुवादः, परमाणुवादः, क्वार्क्स इत्यादि पदैः उच्यमानः, गॉड पार्टिकल इत्यपि अभिधीयमानः। तत्र कुत्रापि स्वारस्यं नास्ति। सैचुरेशन पॉइंट प्राप्तम् इति महान् विज्ञानी सिंहगिरी मठीय भक्तोपि यः अमेरिका देशे आसीत् सः जॉर्ज सुदर्शन महाभागः सोपि प्रस्तुतवान्। शंकर मठे एव भूत्वा सः शास्त्र विचार
प्रस्तावेषु भागं गृह्णन् आसीत्। बेङ्गळूरस्थ शङ्करमठे 5 दिनानि विचारः आसीत्, अहमपि भागभाग आसम्। अर्थात् अयं यः विचारः विशेषेण औचित्यं लभते, इतोपि चर्चाः करणीयाः। इतः परम् आकाशस्य विषये कश्चन छात्रः, वेदान्तछात्रः शोधकार्यं करोति चेत् एते पक्षाः पेन्ड्रोस् इत्यादि वैज्ञानिकैः प्रस्तुतः पक्षः तत्र स्थानं लभेत। कारणं तु अयमेकः दृढीयान् पक्षः न केवलं युक्तिबलेन किन्तु प्रयोगबलेनापि प्रमाणितस्तैः। एतावन्तः विचाराः अपि अग्रे महत्त्वं भजिष्यन्ते। अतः विज्ञानं नाम आधुनिकविज्ञानम् इति नार्थः। आर्षविज्ञानम्, आर्षविज्ञानं यदस्ति तदेव परमार्थतः विज्ञानम् इति ते सर्वे बहवः ऐन्स्टीन् महोदयस्य शिष्याः, तेपि वैज्ञानिकाः, ते भणन्ति, सप्रमाणं साधयन्ति च। एतादृशः कालः अस्ति, अमृतकालः अयं, यत्र च जगद्गुरुत्वं भारतदेशस्य एतैः सर्वैः कारणैः जगद्गुरुत्वं प्रस्थापितं भवेत्। इतः परं तत्र शास्त्रविदां पात्रं महत्। यतोहि वयं भारतीयशास्त्रमूलतः प्रमाणितं सत्यं श्रुतियुक्तानुभूतिभिः प्रयोगतश्च प्रोबिंग एंड प्रूविंग कृत्वा प्रमाणतः अर्थनिर्णयं कृत्वा प्रयोगतश्च साधयित्वा प्रस्तुमः, येन च जगत् आधुनिकजगतः स्वीकारः तत्र निश्चयेन भविष्यति। तन्मार्गे एतादृश उपक्रमाः उपकाराय भवन्ति। वेदविज्ञानगुरुकुले एतादृश विषयाः यज्ञविषयेपि प्रवर्तन्ते, वेदान्तविषयेपि प्रवर्तन्ते। तथैव भाषाविज्ञानं, पदार्थविज्ञानं, प्रमाणविज्ञानम् इत्यादयः, खगोलशास्त्रं, तत्सर्वं संशोधनपक्षे अस्ति। बोधपक्षः, शोधपक्षः। गुरुकुले बोधपक्षस्य प्राथम्यं, वेदविज्ञानशोधसंस्थाने शोधपक्षस्य प्राथम्यम्। उभयमपि एकमित्येव अस्माकं सम्प्रत्ययः। सम्प्रत्ययः विना बोधं शोधो न भवति, विना शोधं बोधेपि प्रामाण्य सिद्धिः शुद्धिः न भवति। तेन कारणेन बोधशोध उभयपक्षस्य दृढीकरणाय एतादृश विद्वत्संवादः विशेषेण सहकरोति। इतोपि वारं वारम् एतादृशाः विद्वांसः आगत्य अस्मदीय साधकान्, छात्रान्, आचार्यांश्च प्रेरयन्तु शास्त्रमार्गे इति अहं सप्रश्रयं प्रार्थयामि। ओम स्वस्ति। स्व आध्यक्ष वचसा अनुगृहीतवद्भ्यः आचार्येभ्यः वेदविज्ञान गुरुकुलपक्षतः वेदविज्ञान शोधसंस्थानपक्षतः च हार्दाः धन्यवादाः वितीर्यन्ते। एवं अस्माकं प्रार्थनाम् उररीकृत्य स्व अत्यमूल्यं कालं दत्त्वा इह सारस्वतं मार्गम् उद्बोधितवद्भ्यः आचार्येभ्यः गणेश ईश्वर भट्टेभ्यः वेदविज्ञान गुरुकुलपक्षतः वेदविज्ञान शोधसंस्थानपक्षतः च हार्दाः धन्यवादाः वितीर्यन्ते। एवं अस्मिन् कार्यक्रमे अस्यां कार्यशालायां च आगत्य कार्यशालायाः यशस्वितायै सहकृतवद्भ्यः सर्वेभ्यः भूरिशः धन्यवादाः वितीर्यन्ते। एवं अग्रिमसत्रेषु सारस्वतग्रन्थाध्ययनमालान्तर्गतत्वेन कार्यक्रमाः सञ्चाल्यन्ते। तत्र भवन्तः सर्वेपि समायान्तु इति निवेदनम् अपि क्रियते। इतः परम् अस्य कार्यक्रमस्य समाप्तिः शान्तिमन्त्रपुरस्सरं भविष्यति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु,
मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।